अस्याश्चाक्षुषिर्विद्या अहरवज्ञानिशरगायत्री छन्दः सूर्यो देवता चक्षुरोगान्यवर्तये विनियोगः। ॐ चक्षुः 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 तेजा स्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् शमय शमय मम जातरूपं तेजो दर्शय दर्शय यथा अहम् अन्धो नास्या तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोर्पार्जितानि चक्षुप्रतिरोधकदुष्कृतानि सर्वाणि निर्मूल्या निर्मूल्या। ॐ नमः चक्षुस्तेजोदात्रे देव्याय भास्कराय ॐ नमः करुणाय करामृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्याय चक्षुतेजसे नमः खेचराय नमः महते नमः रजसे नमः तमसे नमः अस्तु मां सद्गमय तमसो मां ज्योतिर्गमय मम्मरतो माम् अमृतगमय उष्णो भगवान् हुञ्चितरूपः हंसो भगवान् शुचिरप्रतिरूपः याइमां चक्षुष्मतिविद्यां ब्राह्मणो नित्यमधीते न तस्य क्षिरोगो भवति न तस्य कुलो अन्ध्यो भवति अष्टौ ब्राह्मणानि सद्गमया गृहीत्वा विद्यासिद्धिर्भवति। ॐ नमो भगवते आदित्याय अहोवाहिनी स्वाहा।